ओम मुनित्रयं नमस्कृत्य भुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् षष्टितमे पाठे वयं सर्वादौ तावत् विश्वग्देवयोश्च टेरद्रञ्च तावप्रत्यये इति सूत्रं पठितवन्तः। अस्य सूत्रस्य तत्र अर्थः दृष्टः। यद्यपि विगतपाठे एव इदं सूत्रम् आरब्धमासीत्, तस्य उदाहरणमेव अस्माभिः गते पाठे आरब्धम्। तत्र अनयोः सर्वनाम्नः च, अनयोः नाम विश्वदेवयोः सर्वनामशब्दस्य च टेः अद्र्यादेशः स्यात् अप्रत्ययान्ते अञ्चतौ परे इति तस्य अर्थः दृष्टः। तत्र अदद्रि अञ्च इत्यस्यां स्थितौ यणकृतः सम्यक् तस्यां नाम न लोपादिकं कृत्वा अदद्र्यच् इति शब्दः अस्माभिः प्राप्तः। ततः अदसोसेर्दादुदोमः इति सूत्रम् अग्रे आरब्धं। तस्य सूत्रस्य अर्थः दृष्टः। अदसः असान्तस्य दात् परस्य उदूतौ अर्थात् उ ऊ एतौ स्तः दस्य मश्च इति सूत्रस्य अर्थः दृष्टः। अत्रैव व्याख्यायाम् असेः इति कुतः, दात् इति कुतः इति दलप्रयोजनद्वयम् अपि अस्माभिः दृष्टम्। तदनन्तरम् अत्र एकस्मात् उ इत्येतस्मात् दात् उ दोमः उ इत्येतस्मात् तत्र नाम द्वयोः अर्थः कथं लभ्यते। ह्रस्वस्य उकारस्य दीर्घस्यापि उकारस्य तत्र युक्तिः मूले एव दर्शिता। यत् उ इति तत्र उक्तम्, उ इति सुब्लुकि नाम सुब्लुकि नाम क्षन्तव्यः मूलमेव यदि पश्यामः, उ इति ह्रस्वदीर्घयोः समाहारद्वन्द्वः। तत्र व्याख्यायां कथं समाहारद्वन्द्वस्थप्रक्रिया भवति इति विस्तरेण उक्तं पठितं। नाम लौकिकविग्रहः अलौकिकविग्रहः, ततः समासः, ततः सुब्लुक्, नपुंसकत्वं, नपुंसकाश्रितं, ह्रस्वविधानम् इत्यादिकं सर्वं व्याख्यायां विस्तरेण पठितम्। अतः उ इति यत्र लभ्यते अस्मात् ह्रस्वः उकारः दीर्घः ऊकारः अपि ज्ञातो भवति। स च कस्य स्थाने भवति चेत् तत्र उक्तं मूले एव आन्तरतम्यात् ह्रस्वव्यञ्जनयोः ह्रस्वः दीर्घस्य दीर्घः इति व्यञ्जनेन सह अपि यत्किञ्चित् मात्रासाम्यं तत्र आदाय व्यञ्जनस्यापि ह्रस्वत्वं भवति इति सम्यक्। अपि च दीर्घस्य तत्र दीर्घः उ इत्येव भवति। ह्रस्वस्य तु एकमात्राकालिकस्य ह्रस्वस्य उकारस्य विधानं तत्तु निर्विवादम् अथवा स्पष्टमेव, सुस्पष्टमेव, विवादस्तु क्वापि नास्ति, सुस्पष्टमेव इति वक्तव्यम्। तदनन्तरम् अदद्र्यच्सु इत्यत्र प्रथमदकाराकारयोः स्थाने नाम प्रथमः दकारः तस्य स्थाने मकारः, तदुत्तरवर्तिनः अकारस्य स्थाने ह्रस्वः उकारः। द्वितीयः यः द्र्य इत्यत्र विद्यमानः दकारः तस्य स्थाने मकारः, तदुत्तरवर्तीयः रेपः तस्य स्थाने उकारः। एवञ्च नुमादिकं सर्वं विधाय हल्यादिलोपेन सोर्लोपे सति संयोगान्तलोपेन चकारस्य च लोपे सति अमूयङ् इति रूपम् अस्माभिः
प्रथमायां विभक्तौ एकवचने साधितम्। ततः द्विवचने अमूयञ्चौ प्राञ्चौ इतिवत्, बहुवचने अमूयञ्चः प्राञ्चः इतिवत् रूपम् अस्माभिः साधितं दृष्टं। मुख्यः अत्र यः विषयः आसीत् तदेव विश्वग्देवयोश्चटेर्धृञ्चतावप्रत्यये अपि च अदसोऽसेर्दादुदोमः इति सूत्रद्वयेन या मुख्या व्यवस्था पठिता सा तु सर्वत्र समानतया भवति। अतः अग्रे तु इदानीं प्राञ्च इति वदेव रूपाणि अत्र प्रायशः भविष्यन्ति, क्वचित् परिवर्तनम् अस्ति, तत्तु अनुपदमेव अस्माभिः अग्रे पठिष्यते। एवञ्च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः पठिताः। अदद्र्यचस् इति स्थिते उगिदशाम् इति नुमे हल्ङ्यादिलोपे चकारस्य संयोगान्तलोपे नुमोनकारस्य कुन्प्रत्ययस्य कुः इति कुत्वे अदद्र्यङ् इति स्थिते प्रथमदकारस्य मत्वे तदुत्तरस्य अकारस्य उत्वे द्वितीयदकारस्य मत्वे तदुत्तरस्य रेफस्य उत्वे च कृते अमूयङ् इति रूपम् इति भावः। प्रक्रियाक्रमस्तु सूत्रपौर्वापर्यज्ञानवतां सुगमः। अमूयञ्चौ इति प्राञ्चौ इतिवत् रूपम् उत्वमत्वे पूर्ववत् अमुमु इ अच् औ इति स्थिते यणिति विशेषः। नाम तदेव सर्वमपि पूर्वदेव भवति। यण तु अस्माभिः पूर्वमपि कृतः। अदद्रि अच् इत्यत्र यण कृतः खलु, आं तद्वदत्रापि क्रियते, द्विवचनादौ अपि क्रियते इति भावः। क्वचित् यण न भवति, तत् सा चर्चा अग्रे भविष्यति। एवञ्च अदद्र्यच् इति शब्दस्य चकारान्तेषु वयं भवामः, अतः चकारान्तस्य अस्य शब्दस्य तत्र अस्माभिः प्रथमा विभक्तिः साधिता। इतः अग्रे अस्माभिः पठनीयं वर्तते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे तत्र अधुना 61तमः पाठः आरब्धो भवति। सम्यक् 61तमे अस्मिन् पाठे अस्माभिः अग्रे सर्तव्यं वर्तते। तत्र मूलं यदि पश्यामः तर्हि मूले तु प्रथमां विभक्तिं यावत् बहुवचनं यावदेव अस्माभिः चर्चा कृता। ततः अग्रे अन्यानि अपि रूपाणि दत्तानि सन्ति। द्वितीया विभक्तेः एकवचनस्य रूपम् अस्ति मूले अमूयञ्चं, किमपि नास्ति, प्राञ्चम् इति वदेव सेत्स्यति। उत्तमत्वादिकं पूर्वदेव भविष्यति। अदद्र्यच् इत्यत्र सम्यक् अग्रे कथयति अमूयञ्चौ, किमपि नास्ति, यथा प्रथमाविभक्तेः द्विवचने रूपं साधितं तद्वदत्रापि साधनीयम् अमूयञ्चौ इति। बहुवचने अर्थात् द्वितीया विभक्तेः बहुवचने अस्ति तत्र कश्चन विशेषः। यद्यपि सः विशेषः पठितः अस्ति अस्माभिः, तथापि अत्र स्मार्यते। प्रतीच इत्यत्र प्रत्यङ् प्रत्यञ्चौ प्रत्यञ्चः प्रत्यञ्चं प्रत्यञ्चौ प्रतीचः। सम्यक्। अतः तत्र यः विषयः उक्तः सः स्मर्तव्यः। तत्र किमुक्तं? तत्र मूले तु उक्तं किं नाम अचः इति लोपस्य विषये अन्तरङ्गोऽपि यण न प्रवर्तते अकृतव्यूहाः इति परिभाषया, परन्तु व्याख्यात्रा भाष्यस्य प्रामाण्यं प्रदाय किमुक्तं? भाष्ये तु चौ इत्यारम्भसामर्थ्यादेव यणनेति समाहितम् इति। अस्तु, नाम तत्र यण न भवति बहुवचने शसादौ परतः इति तत्र प्रतिपादितं। सम्यक्। अस्तु, इदानीम् अग्रे आगच्छामः। नाम बहुवचने विलक्षणं रूपं साधनीयम् अस्ति, यत्र द्वयोः स्वरयोः अव्यवहितत्वेन श्रवणं जायमानम् अस्ति, दर्शनं वा जायमानम् अस्ति। किन्तद् कथयति अग्रे? इङ्गितं करोति मूलं प्रति व्याख्याता
अमुमु ईच इति पश्यन्तु तर्हि कीदृशं रूपमिदम् अत्र मध्ये अमुमु इत्यत्र एतदनन्तरं यः तत्र उकारः वर्तते अमुमु परतः च ईच इत्यस्य यः ईकारः वर्तते अनयोः मध्ये सन्धिकार्यं न दृश्यते उकारस्य यण न दृश्यते कुतः न दृश्यते तद् अनुपदमेव ज्ञातव्यं वर्तते अथवा अनुपदमेव स्पष्टीभविष्यति अत्र अस्तु कथयति अमुमु इ अच् अस् इति स्थिते एवं खलु अर्थात् अदद्रि अच् इति स्थिते इतः अपि प्राक्तनीं स्थितिं गृह्णीमः यदि अदद्रि अच् अदद्रि इत्यतः अपि प्राक्तनीं स्थितिं यदि गृह्णीमः मूलतः तर्हि अदस् अञ्च न लोपः अदस् अच् विश्वग्देवयोश्च टेरद्रञ्च तावप्रत्यये अदस् इत्यस्य अस् इत्यस्य स्थाने अद्रि आदेशः अदद्रि अच् एवं खलु मुत्वम् उभयत्रापि मुत्वम् उत्वं च अर्थात् मुत्वम् उभयत्रापि अमुमु इ तु तथैव स्थितः अमुमु इ अच् इ इत्यस्य पूर्वं यण कृतः अस्माभिः अदद्र्यच् इत्यादिषु अत्र यण न क्रियमाणः वर्तते कुतः तदेव अत्र विशेषः अस्ति सः विशेषः पठनीयः अस्ति अग्रे कथयति ज्ञास्यते पश्यन्तु अमुमु इ अच् अस् अस् नाम शसः अस् द्वितीया विभक्तेः बहुवचने एषा चर्चा क्रियमाणा वर्तते इति स्थिते नाम अस्याम् अवस्थायाम् अन्तरङ्गोऽपि यण् एवं खलु अचः इति लोपविषये न प्रवर्तते इत्युक्तं खलु पूर्वं तत्र कारणद्वयम् उक्तं ग्रन्थस्य मतद्वारा तु अकृतव्यूहाः पाणिनीयः इति परिभाषया भाष्ये तु तत्र च उदयारम्भसामर्थ्यात् इत्युक्तं सम्यक् तर्हि प्रकृते नाम अन्तरङ्गः अपि यण् यः वर्तते सः अचः इति लोपविषये न प्रवर्तते नाम अत्र लोपः न प्रवर्तते अपि च अचः इत्यस्य विषयः अधुना उपस्थितः वर्तते भवन्तः चिन्तयेयुः किं इतः पूर्वम् अचः इत्यस्य विषयः नासीत् वा सुटि परतः सु औजस् अम् औट् इत्येतेषु परतः अचः इत्यस्य विषयः नासीद् वा चेत् नासीत् यतोहि तदर्थम् अचः इत्यस्य सूत्रस्य प्रवृत्त्यर्थं तत्र भत्वमपेक्षितं कस्सूत्रार्थः लुप्तनकारस्य अञ्चतेर्भस्य अकारस्य लोपः स्यात् इत्यस्ति सूत्रार्थः एवं खलु भस्य भत्वमपेक्षितं भत्वं च शसि परत एव लभ्यते यचिभम् इत्यनेन असर्वनामस्थाने इत्युक्तत्वात् सम्यक् कथयति अपि च तद्विषये सिद्धान्तः प्रतीच् इत्यत्र प्रतिपादित एव अन्यथा तत्रापि यण् यदि स्यात् तर्हि तु तत्र चौ इत्यनेन दीर्घः कस्य कर्तव्यः प्रति इत्यत्र अकारोत्तर तकारोत्तरवर्ती इकारः एव न लब्धः तर्हि दीर्घः कस्य कर्तव्यः वा न वा एवं किल अतः अत्र नाम सः सिद्धान्तः समर्थव्यः तावदेव नूतनः विषयः यः कोऽपि नास्ति प्राक्तनः एव विषयः अस्ति परन्तु तस्य अत्र प्राप्तिः अस्ति सा प्राप्तिः कथमस्ति अवगन्तव्यं तत् अस्तु इति लोपविषये न प्रवर्तते इति उक्तरीत्या अकृते यणि यण् न भवति कथयति अचः इति अकारलोपे कस्याम् अवस्थायाम् अवस्था उपरि दर्शिता एव अस्ति अमुमु इ अच् औ क्षन्तव्य शसि शसि अमुमु इ अच् अस् यण् तु न भवति सिद्धान्तमाश्रित्य कथयति अचः इति अकारलोपः अकारस्य लोपः कृतः तर्हि का स्थितिः लब्धा
अमुमु इ चि अस्। सम्यक्। अधुना चौ इति इकारस्य दीर्घ इति भावः। चौ इत्यनेन यः इकारः तत्र वर्तते तस्य दीर्घो भवति। कः तत्र का स्थितिः लब्धा? अमुमु इ च अस्। अमुमु इ चस्। एवं खलु। तर्हि तत्र अमुमु ईचस् इत्यवस्थायां सस्य रूपे विसर्गे सति अमुमु ईचः इति रूपं सिद्धं भवति। सम्यक्। इदानीम् अग्रिमा अत्रैव जिज्ञासा उत्पन्ना स्यात्। मम तु उत्पन्ना अस्ति। अमुमु ईचः इति अस्तु। इ इत्यस्य परनिमित्तः यण् न भवति। अचः इति लोपे कर्तव्ये अन्तरङ्गोऽपि यण् न प्रवर्तते, अङ्गीकुर्मः। परन्तु अमुमु ईच इत्यत्र उकारस्य यण् कुतः न भवति इति चेत् तत्र उकारः एव नास्ति। यण् केन कर्तव्यः? इको यणचि। सा का? सा सपादसप्ताध्यायी। अत्र उकारः केन आगतः अस्ति? अदुसो सेर्दातुदोमः इत्यनेन। तेन उक्तं यद् विहितं तत्तु इको यणचि इति न जानात्येव। न जाना चेत् तर्हि तत्र कः अस्ति? तत्र रेफः अस्ति। एवं खलु। यदि रेफस्य उत्तमं विहितम्। अतः इको यणचि तु तत्र रेफमेव पश्यति मकारात् परतः। अतः उकारस्य अभावे सति तत्र उकारस्य यण् न भवति। अतः अमुमु ईचः इत्येव तत्र प्रयोगः। हर इह इत्यादिषु यथा व्यवस्था ज्ञाता तद्वदेव अत्र प्रयोगः। अतः अमुमु ईचः इत्येव अत्र प्रयोगः बहुवचने भवति इति भावः। सम्यक्। इति द्वितीया। व्याख्याता अग्रे किमपि कथयन् अस्ति? न, सः अग्रे गतवान्। अस्तु। परन्तु इतः पूर्वं प्रथमा नाम सम्बोधनप्रथमा अपि नोक्ता अस्माभिः। तत्र यद्यपि विशेषः नास्ति, प्रथमावदेव सम्बोधनप्रथमा अस्ति। तर्हि सम्बोधनप्रथमा कथं? हे अमुमु यं, हे अमुमु यञ्चौ, हे अमुमु यञ्चः इति। एवं खलु। द्वितीया कथं? द्वितीया सद्यः एव निर्मिता। अमुमु यञ्चम्, अमुमु यञ्चौ, अमुमु ईचः। सम्यक्। शसि परतः रूपं साधितं यदि, तर्हि तृतीया विभक्तेः एकवचने केवलस्य प्रत्ययस्य एव भेदः अस्ति। अन्या सर्वा अपि प्रक्रिया द्वितीया विभक्तेः बहुवचनवदेव। तत्र किं रूपम्? अमुमु ईचा। परन्तु तृतीया विभक्तेः द्विवचने यण् भविष्यत्येव। अचः इत्यस्य कर्तव्यतायां कुतः तत्र भत्वं नास्ति? न क्षन्तव्यः। अचः इत्यस्य प्रवृत्तिरेव नास्ति। कर्तव्यता कुतः? यतोहि भत्वं न लभ्यते। भत्वाय अजादिः यजादिः वा अजादिः यकारादिः वा विभक्तिः परतः अपेक्षिता भवति। एवं खलु। तर्हि तत्र अमुमु यच् अथवा मूलतः अपि स्वीकर्तुं शक्नुमः। अदद्रेच् भ्याम् उत्तमत्वात् अमुमु यच् भ्याम्, अमुमु यच् भ्याम् इत्यवस्थायां कथयति चोः कुः इति कुत्वम् इति विशेषः। एवं खलु। तर्हि किमायाति? अमुमुक् भ्याम् तस्य जष्टुम् अमुमुग्भ्याम्, अमुमुग्भ्याम् इति रूपं तृतीया द्विवचने। बहुवचने अमुमुग्भिः। एवं खलु। कथयति व्याख्याता कथयति। अग्रिमाणि अपि रूपाणि वदिष्यामः, परन्तु ततः पूर्वं व्याख्याता कञ्चन विषयं कथयन्नस्ति। कथयति इकारे परे मकारात् उकारस्य यणमाशङ्क्याः
आम्, एषः विषयः उक्तः, परन्तु एषः विषयः अमुमुग्भ्याम् इत्यत्र नान्तर्भवति। अयं विषयः अमुमु ईचः अमुमु ईचा अग्रे च चतुर्थ्यां भविष्यति, चतुर्थ्यां च अन्तर्भविष्यति इति भावः। एवं खलु? अतः तत्र आम्, मुत्वस्य असिद्धत्वात् नयण, अयं विषयः अमुमु ईचः इत्यत्र मया उक्तः। नाम इको यणचि इति अदसोसेर्दाद्दोमः इति सूत्रमेव न जानाति तेन यद् मुत्वं विहितं, मत्वम् उत्वं, मत्वं च उत्वं च मुत्वं इति भावः। न मच उच मु मु इत्यस्य भावः मुत्वम् इति भावः। अतः मुत्वस्य असिद्धत्वात् यण न भवति। क्व यत्र यत्र भत्वप्रसङ्गः वर्तते तत्र तत्र, नाम अमुमु ईचा इत्यादिषु। आम्, तर्हि यद्यपि इदं मूले अमुमु ईच् इत्यतः पूर्वं वक्तव्यम्, अस्तु पश्चादपि उक्तः चेत् चिन्ता नास्ति। अमुमु ईच् इत्यस्य सिद्धेः पूर्वमेव तत्र मुत्वस्य असिद्धत्वान्नयण इति वक्तव्यम्, अथवा पश्चात् वा वक्तव्यम्। अस्तु, तथापि वयं तु क्रमेण पठन्तः स्मः। ग्रन्थकारस्य का विवक्षा वर्तते, व्याख्यातुः का विवक्षा वर्तते इति गृहीतुं किञ्चित् तु समर्थाः जाताः स्मः। अस्तु, अग्रे चतुर्थी विभक्तिः अस्ति, तत्रापि भत्वम् अस्ति। अचः चौ इत्यादिकं सर्वं भविष्यति। पुनश्च अचः इति कर्तव्यया इत्यस्य कर्तव्यतायां यण न भविष्यति, अन्तरङ्गोऽपि यण न प्रवर्तते। अकृतव्यूहाः पाणिनीयाः अथवा चौ इति विधानारम्भसामर्थ्यात् महाभाष्यस्य सिद्धान्तं पुरस्कृत्य वा। सम्यक्। अग्रे कथयति। अमुमु ईचे द्विवचने पूर्ववत् अमुमुग्भ्यां, बहुवचने भ्यस् प्रत्यये सति अमुमुग्भ्यः। पञ्चमी विभक्तेः एकवचनस्य रूपं प्रस्तुतवान् व्याख्याता। अमुमु ईचः, द्विवचने अमुमुग्भ्यां पूर्ववत्, बहुवचने अपि पूर्ववदेव अमुमुग्भ्यः। षष्ठीविभक्तेः एकवचने अमुमु ईचः इत्येव, द्विवचने अमुमु ईचोः। ओस् भवति खलु, अतः भत्वम् अस्ति। अत्रापि अचः चौ इत्यादिकं सर्वं प्रवर्त्स्यति। अमुमु ईचोः, बहुवचने अमुमु ईचाम्, अत्रापि अजादिः परतः वर्तते, अतः भत्वप्रसङ्गात् अचः चौ इत्यादिकं भविष्यति। अमुमु ईचाम् इति षष्ठी बहुवचनेपि सिद्धं। सप्तमीविभक्तेः व्याख्यात्रा तावत् अमुमु ईचोः इति दत्तं। सप्तमीविभक्तेः एकवचने अमुमु ईचि, यतोहि अत्रापि अजादिविभक्तिः परतः वर्तते। भत्वात् अचः चौ इति अत्रापि प्रवर्त्स्येते द्वे सूत्रे अपि। ओसि परतः पुनः पूर्ववत् अमुमु ईचोः। बहुवचनस्य रूपं व्याख्यात्रा प्रदत्तं वर्तते। अमुमु यक्षु, अमुमु यच् इति भवति खलु, सुप्रत्ययः। कुत्वं चोः कुः, अमुमु यक् सु। ततः षत्वम् आदेशप्रत्यययोः अमुमुक् सु, अमुमुक् षु मेलनेन अमुमुक्षु इति प्रयोगः तत्र सिद्धो भवति। सम्यक्। इति एतावता अस्माभिः एकप्रकारेण अत्र अमुमुयं नाम अदद्र्यच् इत्यस्य शब्दस्य रूपाणि साधितानि। अत्र त्रिविधानि रूपाणि निर्मातव्यानि वर्तन्ते। अन्येपि सिद्धान्ताः, सूत्रार्थपरतयापि सिद्धान्ताः अत्र द्रष्टव्याः वर्तन्ते। अस्तु, इदानीम् अग्रे किमुच्यमानं वर्तते, नाम एतावान् विषयः यः पठितः तं विषयं बुद्धौ स्थापयन्तः अग्रे गच्छामः। इदानीम् एतावता अमुमुयञ्च एवं रीत्या रूपाणि साधितानि खलु। इतः परं तत्र अदमुयञ्चौ अदमुयञ्चः इत्यादीनि इत्येवमपि अत्र रूपाणि सम्भवन्ति इत्येतस्मिन् विषये वयम् अधुना पठामः।
सम्यक्। तत्र कथयति, इतः पश्यामः, मतान्तरमाह इति। अन्यत् मतं कथयति। अपि च वयम् एकषष्टितमं पाठमस्य प्रकरणस्य आरब्धवन्तः स्मः इति मया उक्तम् एव स्यात् आरम्भे इति स्मरामि। अस्तु, मध्ये स्मारितं किञ्चिदेव, यद्यपि तेन प्रयोजनं नास्ति, परन्तु स्मरणाय क्व स्मः वयम् इति। अस्तु, मतान्तरमाह किं कथयति? अन्त्यबाध इति। मूले पश्यन्तु, अन्त्यबाधे अन्त्यसदेशस्य इति काचित् परिभाषा एव वर्तते। अन्त्यबाधे अन्त्यसदेशस्य इति। अस्याः परिभाषायाः अर्थः सामान्यतया ज्ञेयः, वदिष्यति, व्याख्याता वदिष्यति, अदु पदपरिचयः। एषा सर्वापि विचारणा अधुना तत्र मतान्तरं पुरस्कृत्य अदमुयङ् इत्यादीनि अपि रूपाणि भवन्ति। एतावता कानि साधितानि? अमुमुयङ्, एवमेव अदमुयङ्, अदमुयञ्चौ इत्यादीनि अपि रूपाणि भवन्ति इत्यपि किञ्चन मतान्तरम् अस्ति अत्र। तन्मतान्तरं कथं सम्पद्यते अथवा का युक्तिः तत्र इति वयम् अधुना पठितुम् आरब्धवन्तः स्मः। अस्तु, एवञ्च तत्र परिभाषा अस्ति का? अन्त्यबाधे अन्त्यसदेशस्य। अन्ते भवः अन्त्यः, अथवा अन्ते भवम् अन्त्यम्। अन्त्यस्य बाधः अन्त्यबाधः, तस्मिन् अन्त्यबाधे अन्त्यसदेशस्य। अन्त्यश्चासौ सदेशश्च। अन्त्यसदेशः प्रायः इत्थमेव स्यात्, विशेषः यदि स्यात् अग्रे द्रक्ष्यते। सद्यः एवमेव भवतु, अग्रे यदि अत्र दोषः स्यात् परिष्करिष्यामः अग्रे। अन्त्यसदेशः तस्य अन्त्यसदेशस्य, एवं रीत्या इदं षष्ठ्यन्तम् अत्र भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। सम्यक्। नाम परिभाषायाः अर्थं कथयन्नस्ति। अलोन्त्यपरिभाषायाः अप्रवृत्त्या अस्याः परिभाषायाः अर्थं कथयन्नस्ति। कस्याः परिभाषायाः? या परिभाषा महाभाष्यादिषु उक्ता अन्त्यबाधे अन्त्यसदेशस्य। कथयति, अलोन्त्यपरिभाषायाः अप्रवृत्त्या, अलोन्त्यस्य इति अष्टाध्याय्यां या परिभाषा पठिता, तस्याः परिभाषायाः अप्रवृत्त्या, नाम क्वचित् तस्याः यत्र तस्याः प्रवृत्तिः न भवति, अन्त्यस्य कार्याभावे, नाम तस्याः प्रवृत्तिः यदि नास्ति तर्हि अन्त्यस्य कार्यमपि न भवति। तस्याः प्रवृत्तिः यदि अस्ति तर्हि अन्त्यस्य अल आदेशः स्यात् इति अस्माभिः पूर्वं पठितमेव वर्तते। षष्ठीनिर्दिष्टस्य अन्त्यस्य अल आदेशः स्यात् इति पूर्वं पठितमेव अस्ति। यदि तु तस्याः प्रवृत्तिरेव नास्ति तर्हि तु तदेव अन्त्यस्य कार्याभावे, तर्हि सा अन्त्यस्य कार्यमपि न करोति। स्पष्टः अस्ति विषयः। कथयति, कार्याभावे सति अन्त्यसमीपवर्तिनः कार्यं भवति इत्यर्थः। तर्हि तस्य अन्त्यस्य मास्तु अन्त्यसमीपवर्ती यः अस्ति तस्य कार्यं भवति इति अर्थः। इति अर्थः कस्याः परिभाषायाः? अन्त्यबाधे अन्त्यसदेशस्य इत्यस्याः परिभाषायाः अयमर्थो भवति। सम्यक्। अग्रे कथयति, प्रकृते च अदसि इति नावयवषष्ठी किन्तु स्थानषष्ठी इति। पूर्वं किमुक्तम्? क्व अदसोऽसेर्दादुदोमः इत्यत्र अदस इति अवयवषष्ठ्यन्तम् इत्येव उक्तम् अस्ति खलु। अत्र किम् उच्यमानम् अस्ति? अत्र विरुद्धम् उच्यमानम् अस्ति, एवं खलु? एवं किल? किं कथयति? आम्, कुत्र गतं? न लभ्यते। लब्धं। प्रकृते च अदस इति न अवयवषष्ठी,
पूर्वं तु उक्तम् अवयवषष्ठी अस्ति। अत्र नाम इदं मतान्तरम् अतएव मतान्तरं स्वीकृत्य एव वयं गच्छन्तः स्मः। एतेषां मते किमस्ति यत् अत्र अदसः इति स्थानषष्ठी अस्ति, एवं खलु। एषा अवयवषष्ठी नास्ति, एषा स्थानषष्ठी वर्तते। स्थानषष्ठी यदि अस्ति तर्हि स्थानषष्ठ्याः नियामिका परिभाषा अपि अवश्यम् उपतिष्ठते। का? अलोन्त्यस्य। तदेव कथयति, नाम तदेव अदसः इत्यत्र अवयवषष्ठी स्थानषष्ठी इति मतभेदकारणात् एव वस्तुतः अदमुयङ् इति रूपम् अग्रे लप्स्यते। अस्तु, कथं लप्स्यते तत्तु वयं पठन्तः एव स्मः। सम्यक्, तर्हि कथयति स्थानषष्ठी अस्ति, अग्रे उक्तवान्। ततश्च अलोन्त्यस्य इति उपतिष्ठते। ततः अग्रे कथयति असान्तस्य अदसः। नाम सूत्रार्थः तर्हि कथम् आगमिष्यति? यदि अदसः इत्यत्र स्थानषष्ठी उक्ता तर्हि सूत्रार्थः कथं लप्स्यते? यः सूत्रार्थः पूर्वमूले कृतः तथा न, भिन्नतया भिन्नप्रकारेण लप्स्यते। पश्यन्तु, कथयन्नस्ति तदेव। असान्तस्य अदसः अन्त्यस्य दातपरस्य उत्वं दस्य च मः इति फलितम् इति अर्थः लब्धः। पूर्वमपि यः अर्थः लब्धः पश्यन्तु, तस्मिन् अस्मिंश्च भेदः अस्ति खलु। पूर्वं किमुक्तम्? अदसः असान्तस्य दातपरस्य उदूतौ स्तः दस्यमश्च, एवं खलु। अदसः अदस्य यः असान्तः वर्तते तस्य अवयवभूतः दकारात् परतः यः कोऽपि वर्तते, स्वरो वा व्यञ्जनं वा, तस्य उत् वा ऊत् वा भवति इति अवयवषष्ठ्याः अर्थः लब्धः वर्तते। प्रकृते तु तदेव कथयति, नाम असान्तस्य अदसः, नाम स्थानषष्ठी यदा स्वीक्रियते तर्हि असान्तः यः अदसशब्दः तस्य अन्त्यस्य इति अर्थः कुतः लब्धः? अलोन्त्यस्य इति परिभाषाबलात्। यतोहि स्थानषष्ठी इत्यस्यापि तत्र नियमनं कुर्वती अलोन्त्यस्य इति अत्र प्रवृत्ता परिभाषा, अतः अयम् अर्थः लभ्यते, एवं खलु। कथयति असान्तस्य अदसः अन्त्यस्य दातपरस्य उत्वं, अन्त्यः यः वर्तते दकारात् परतः तस्य उत्वं दस्य च म इति फलितम्, एवं खलु इति सूत्रार्थः लब्धः। स्थानषष्ठीमाश्रित्य कथयति अग्रे अदसः च अन्त्यवर्णः सकारः। सम्यक्, दातपरः न भवति, एवं खलु। अदसशब्दः यः वर्तते तस्य अन्त्यवर्णः यः वर्तते सः कः? सकारः। सः दकारात् परतः न भवति। यद्यपि सूत्रार्थः कः लब्धः वर्तते? असान्तस्य अदसः अन्त्यस्य, नाम सः सकारान्तः न भवतु। कः? अदसशब्दः। परन्तु अदस् इति सकारावस्थायामेव कथयति अदसः अन्त्यवर्णः सकारः दातपरो न भवति। कुतः? तदेव कथयति अद्र्यादेशे कृते तु अदस् इत्यत्र अस् इत्यस्य वयम् अद्रि इति आदेशं कुर्मः विश्वग्देवयोश्च टेरध्रञ्च तावप्रत्यये इत्यनेन, एवं खलु। अतः तत्र अद्र्यादेशे कृते, नाम अद्र्यादेशः यदा क्रियते अदद्रि इति खलु लभ्यते स्थितिः। कथयति इकारः अन्तः, तदा तु इकारः अन्तः वर्तते कस्य? अदसशब्दस्य। यतोहि अदसः एव अवयवस्य स्थाने अद्रि इति आदेशः कृतः वर्तते, अतः अदस्त्वम् अदद्रि इत्यस्यापि वर्तते, एवं खलु। कथयति अदद्र्यादेशे कृते इकारः अन्तः, सः अपि दात्परो न भवति। असान्तस्य इत्युक्तम् अङ्गीकुर्मः, नाम स्थानषष्ठी यत्र वर्तते तत्रापि असान्तस्य इति अर्थः एव उच्यते। अस्तु, असान्तं स्वीकरोतु।
अद्र्यादेशानन्तरम् अयम् अदसशब्दः असान्तः एव खलु लब्धः। तत्र यः अन्त्यः इकारः वर्तते सः किं दकारात् परतः अस्ति वा वदतु। इति चेत् सः दकारात् परः नास्ति, परन्तु सूत्रार्थः स्थानषष्ठीम् आश्रित्य कीदृशः लभ्यमानः अस्ति। असान्तस्य अदसः अन्त्यस्य दात् परस्य सः अन्त्यः दकारात् परतः अपेक्षितः। अद्रीति आदेशः कृतः चेत् तर्हि का स्थितिः लब्धः। अदद्रि अदद्रि इत्यत्र यः दकारः वर्तते प्रथमो वा द्वितीयो वा ततः परतः अन्त्यः इकारः लभ्यते वा न लभ्यते। मध्ये व्यवधानम् अस्ति। द्वितीयं दकारं पश्यन्तु, रेफस्य व्यवधानम् अस्ति। अदद्रि अदद्रि एवं खलु। सोऽपि दात् परो न भवति, नाम दकारात् परतः न भवति। कथयति ततश्च अलोन्त्यपरिभाषायाः अप्रवृत्त्या। तथा चेत् अलोन्त्यपरिभाषा न प्रवर्तते खलु। नाम कुतः न प्रवर्तते नाम तत्र अदसो सेर्दाद्लोमः इत्यस्य स्थानषष्ठीम् आश्रित्य ततः विश्वक्देवयोश्च इति इत्यादि द्वारा अद्रीति आदेशं कृत्वा तदेव अदसो सेर्दाद्लोमः इत्यत्र स्थानषष्ठीम् आश्रित्य यः सूत्रार्थः उत्पन्नः अस्ति तत्सूत्रार्थद्वारा यानि निमित्तानि अत्र अपेक्ष्यन्ते अलोन्त्यस्य परिभाषायाः प्रवृत्त्या तानि निमित्तानि न लभ्यन्ते। दातपरत्वम् अत्र अन्त्यस्य इकारस्य न लभ्यते। दातपरत्वम् अन्त्यस्य इकारस्य यदि न लभ्यते तर्हि स्वतः एव अत्र अलोन्त्य इति परिभाषा निवृत्ता भवति खलु। कथं वा इकारस्य स्थाने अत्र आदेशः क्रियमाणः वर्तते। यतोहि दकारात् परत्वम् इकारस्य अन्त्यस्य लाभः नाम प्राप्तिः न भवति इति भावः। सम्यक्, अतीव अवधानेन अत्र विषयः श्रोतव्यः। तदेव अत एव कथयति नाम ततश्च अलोन्त्यपरिभाषायाः अप्रवृत्त्या अन्त्यस्य आदेशबाधे अन्त्यः यः वर्तते तस्य आदेशस्य बाधः अत्र भवति। बाधे सति एवं खलु। एतत् सर्वमपि अन्त्यबाधे अन्त्यसदेशस्य इत्यस्य प्रपञ्चनं प्रचलति। अन्त्यस्य आदेशबाधे सति अन्त्यसमीपवर्तिनः एव दात्परस्य उत्वन् एवं खलु। तर्हि तत्र अन्त्यसमीपवर्ती यः वर्तते कः दातपरतः। अदद्रि इत्यत्र अन्त्यः कः इकारः, तत्समीपवर्ती कः दकारात् परतः अन्त्यसमीपवर्ती च अपेक्षितः। अतः अन्त्यः यः अस्ति तस्मात् परतः समीपवर्ती यः अस्ति तम् अन्वेष्टुं न गच्छामः। दकारात् परतः अन्त्याच्च प्राक्तनः यः समीपस्थः वर्तते तस्य उत्वं दस्य चमः एवं खलु। तर्हि अदद्रि इत्यत्र रेफः यः वर्तते तस्य स्थाने उत्वं भविष्यति। अदद्मि अपि च तस्मात् प्राक्तनः यः दकारः तस्य मत्वम् पूर्वं मया किमुक्तम् अदद्मि न अदद्मि पश्चात् मकारानन्तरं मत्वानन्तरम् आगमिष्यति खलु। एतावता किम् आयातम् अदद् उ इ इकारस्य पूर्वं यः रेफः दकाराच्च परतः यः रेफः तस्य खलु उ जातः अददु इ। इदानीं तस्मात् उकारादपि पूर्वं यः दकारः यः रेफात् पूर्वम् आसीत् पूर्वं तस्य स्थाने मकारः अदमु इ एवं खलु। तदेव कथयन्नस्ति दस्य चमः इति। ततः कथयति
न तु ततः प्राचीनयोरपि दकार तदुत्तरवर्णयोः मुत्वमित्यर्थः। नाम ततः अपि प्राक्तनं दकाराकारौ स्तः खलु। अदद्र इत्यत्र अद, अथवा अदमु इ इत्यत्र मु इत्येतस्मात् पूर्वमपि दकारः अकारः च अस्ति खलु। दकार तदुत्तरवर्णयोः नाम दकारस्य ततः च परतः विद्यमानः अकारः तस्य च उत्वं न भवति इत्यर्थः। कस्य? अन्त्यसबाधे अन्त्यसदेशस्य। एवं खलु। वा न वा? अन्त्यसदेशस्य नाम तदेव समीपे एव यः सदेशी वर्तते, सदेशः यः वर्तते, समानः देशः यस्य, कीदृशस्य? समीपस्थः एव यः वर्तते। कस्मात्? अन्त्ये यः विद्यमानः तस्य समीपस्थः। यतोहि अन्त्यस्य तु कार्यस्य निवृत्तिः जाता। कुतः? अलोन्त्यस्य इति परिभाषायाः प्रवृत्तिरेव न भवति। कुतः? दकारात् परत्वं तस्य न लभ्यते। यदि स्थानषष्ठीं तत्र स्वीकुर्मः, क्व अदसोसेर्दादोमः इत्यत्र, तदा अतः एतत् परिभाषाबलादेव अदद्रि अच् इत्यवस्थायाम् अदद्रि इत्यत्र इकारात् पूर्वं दकारात् च परतः विद्यमानः रेफः तस्य स्थाने एव उत्वं, ततः च पूर्वं विद्यमानस्य दकारस्य मत्वं भवति। अपरेषां मते सोऽयं सर्वोऽपि अर्थः अदसोऽसेर्दाद्दोमः इत्यत्र स्थानषष्ठीम् आश्रित्य लब्धः। इयञ्च स्थानषष्ठी तत्र मतान्तर लब्धा, नाम मतान्तरं पुरस्कृत्य अस्माकं कृते प्राप्ता वर्तते। एवं खलु। यद्यपि किं मतम् अत्र स्वीकर्तव्यम् इति तु निर्णयः अग्रे भविष्यति। इतोपि एकं मतम् इतोपि अस्ति अत्र अन्यत् भिन्नं, तदपि द्रक्ष्यामः। इदं द्वितीयं मतम् अत्र प्रचलति। त्रिविधानि रूपाणि अत्र भविष्यन्ति इति मया उक्तम् एव। तर्हि एतावता किम् आयातं? तदेव मूले उक्तं खलु। अन्त्यबाधे अन्त्यसदेशस्य इति परिभाषाम् आश्रित्य परस्य एव मुत्वं वदतां मते, नाम इति ये कथयन्ति केचन जनाः, तेषां मते अदमुयम् इति रूपं सिद्धं भवति। तर्हि एतावता किमायातं वर्तते? व्याख्यायां यद्यपि इतोपि विचाराः सन्ति तान् अपि द्रक्ष्यामः। अदमुयम् इत्यस्य रूपसिद्धिमेव कुर्मः। एवं खलु। तत्र अदद्रि अच् इकारात् प्राक्तनस्य, नाम तदेव अलोन्त्यस्य इति परिभाषायाः प्रवृत्त्या अन्त्यबाधे अन्त्यसदेशस्य इत्यस्य च परिभाषायाः प्रवृत्त्या अदसोऽसेर्दादोमः इत्यत्र षष्ठ्याः च आश्रयणेन अदद्रि इत्यत्र इकारात् पूर्वं यः रेफः तस्य मुत्वं, क्षन्तव्यः तस्य उत्वं, ततः च पूर्वं विद्यमानस्य दकारस्य मुत्वम्। अदमु इ अच् यण अदमु यच्। एवं खलु। तदनन्तरं सुप्रत्ययः अदमु यत्सु, ततः नुमागमः उदिजां सर्वनामस्थाने अधहतोः अदमु य न च सु हल्ङ्यायनासोर्लोपः अदमु य न च संयोगान्तस्य लोपः इत्यनेन चकारलोपः अदमु यन् क्विन् प्रत्ययस्य कुः इत्यनेन तत्र कुत्वम् अदमु यङ् इति सिद्धम्। सम्यक्। अपेक्षितं चेत् सर्वाणि रूपाणि अत्र एव सद्यः वक्तुं शक्यन्ते। अदमुयं, अदमुयञ्चौ, अदमुयञ्चः, हे अदमुयं, हे अदमुयञ्चौ, हे अदमुयञ्चः। सम्बोधनं द्वितीयायाम् अदमुयञ्चम्, अदमुयञ्चौ, अदमु ईचः। अत्र किञ्चित् अवधानं भवतु।
एवं खलु? अग्रे आम्, तत्र तृतीया खलु? सत्यं, तत्र अदमु ईचा अदमुग्भ्यां नैव अदमु यग्भ्याम् अदमु यग्भ्याम् अदमु यग्भिः अदमु चतुर्थी अदमु ईचे अदमु यग्भ्याम् अदमु यग्भ्यः पञ्चमी अदमु ईचः अदमु यग्भ्याम् अदमु यग्भ्यः षष्ठी अदमु ईचः अदमु ईचोः अदमु ईचां सप्तमी अदमु ईचि अदमु ईचोः अदमु यक्षु। एवं रीत्या द्विविधानि रूपाणि द्वितीयकोटौ मतान्तरमाश्रित्य इमानि अपि रूपाणि अत्र भवन्ति इति विशेषः। सम्यक्। ततः इदानीं व्याख्यायां प्रविशामः। व्याख्यायाम् इदानीं केचन उद्ग्रन्थाः विचाराः उक्ताः सन्ति। तान् विचारान् यथाशक्ति यथा सामर्थ्यं शृणुमः, अवगन्तुं यत्नं कुर्मः। अवगम्यन्ते चेत् वरम्, अन्यथा मूले यावदवगतं तावद् अपि स्पष्टम् अथवा तावदपि अलम्। अस्तु, कथयति नन्वेवं सति नाम कथं सति? अन्त्यबाधे सदेशस्य नाम यत्र अलोन्त्यपरिभाषायाः बाधो भवति तत्र अन्त्यः यः वर्तते तत्समीपवर्तिनः दकाराच्च परतः तस्य आदेशः भवति इति सिद्धान्तं यदि स्वीकुर्मः, वस्तुतः अर्थः कः अस्य? व्याख्यात्रा यः अर्थः उक्तः स एव अर्थः पूर्वं यः अस्ति सः अस्ति। अदसोऽसेरदागमः इति तु तस्य अत्र प्रसङ्गः अस्ति इति कृत्वा तादृशः अर्थः आगतः यत् अन्त्यः यः इकारः तस्मात् पूर्वं रेफस्य दकाराच्च परतः रेफस्य उत्वं भवति, दकारस्य च मत्वं भवति। यत्र अदसोऽसेरदागमः इत्यस्य प्रसङ्गः नास्ति, अन्यस्य कस्यचित् उदाहरणस्य प्रसङ्गः अस्ति, तत्र तु अयमेव अर्थः सर्वत्र सार्वत्रिकः अर्थः ग्राह्यः। कः? यः व्याख्यात्रा पूर्वमुक्तः। किं कः अर्थः? अन्त्यबाधः इति। एतदनन्तरं पश्यन्तु व्याख्यायां किमुक्तम्? अलोन्त्यपरिभाषायाः अप्रवृत्त्या अन्त्यस्य कार्याभावे सति अन्त्यसमीपवर्तिनः कार्यं भवति इत्यर्थः। इति तत्र अन्त्यबाधे अन्त्यसदेशस्य इत्यस्याः परिभाषायाः अयमेव अर्थः, परन्तु एषा परिभाषा यदा अदसोऽसेरदागमः इत्यत्र वृत्तिमर्हति तदा तत्र अर्थभेदः नाम अदसोऽसेरदागमः इति सूत्रमिश्रितः अर्थः अत्र भवति। शुद्धः अर्थस्तु अयमेव यः अधुनैव उक्तः। अस्तु, अग्रे गच्छामः। कथयति पुनः तथैव तत एव पठामः। किं कथयति? नन्वेवं सति णोनः इति धात्वादेः विहितं नत्वम्। एवं खलु? उदाहरणाय तत्र णीयप्रापणे इति धातुः अस्ति, तत्र यः णकारः णवर्णः तस्य स्थाने नत्वं खलु वयं कुर्मः वा न वा? नी इति धातुः लभ्यते, तस्मात् लडादिषु कार्येषु कृतेषु नयति इति रूपं साधयामः। दिवादिगणस्थः धातुः। एवमेव नमति इत्यत्र धातुः णमप्रह्वत्वे इति भवति। तत्र णकारः यः वर्तते तस्य णकारस्य स्थाने णोनः इत्यनेन नत्वं क्रियते। णोनः इत्यस्य कोऽर्थः? णकारस्य नकारः इति भवति। अस्तु, इति तस्य अर्थः दृष्टः। आगच्छन्तु इदानीं पुनः आरम्भं कुर्वन्तु। नन्वेवं सति णोनः इति धात्वादेः णकारस्य विहितं नत्वं नेता इत्यत्र एव स्यात्। एवं खलु? यतोहि नेता इत्यत्र कः धातुः वर्तते? ण्य इति धातुः वर्तते। सम्यक्। ण्य इत्यत्र यः णकारः अस्ति तस्य णकारस्य णोनः इत्यनेन नत्वं भवति, नकारादेशः भवति। सम्यक्। नि तृच्
सार्वधातुकारधातुके इत्यनेन धातोः गुणः नेतृ नेतृ इति मूलशब्दः ऋकारान्तः सिद्ध्यति। विभक्तिकार्ये कृते नेता इति रूपं सिद्ध्यति। ऋकारान्ताश्च शब्दाः अस्माभिः पूर्वं पठिताः एव। सम्यक्। ततः कथयति अलोन्त्यपरिभाषायाः अप्रवृत्त्याः अग्रे कथयति नैव पुनः गच्छन्तु। इत्यत्र एव स्यात् अग्रे कथयति नमति इत्यत्र न स्यात्। नमति इत्यत्र न स्यात् इति चेत् मैवं परन्तु किमर्थं न स्यात् इति अपि खलु अवगन्तव्यं। यदि णोनः इत्यत्र स्थानषष्ठी अस्ति एवं खलु णकारस्य नकारः भवति। णि इत्यत्र तत् क्षन्तव्यः। णि इत्यत्र ण इति अस्ति एवं खलु। तत्र णोनः इत्यत्र णः इति स्थानषष्ठी अस्ति खलु। स्थानषष्ट्याः नियामिका परिभाषा उपतिष्ठते का अलोन्त्यस्य एवं खलु। षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। भवन्तः निश्चयेन अवगन्तुं शक्नुवन्ति, ध्यानेन शृण्वन्तु। षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। तर्हि नेता इत्यत्र धातुः कः णि, तत्र अन्त्यः अल् कः इ, तस्य एव आदेशः स्यात्। परन्तु सः कः, सः इ अस्ति अथवा ण अस्ति, इ अस्ति, ण तु नास्ति। अतः अलोन्त्यस्य इति परिभाषायाः प्रवृत्तिरेव न भवति। भवति चेदपि णोनः इति सूत्रकारणात् तत्र तस्याः प्रवृत्तिः बाधिता भवति। कुतः? यतोहि अन्त्यवर्णः तत्र ण नास्ति भोः, अन्त्यवर्णः तु तत्र इ अस्ति। न वा? यथा अदसोसेर्दादोमः इत्यस्य प्रवृत्त्या अलोन्त्यपरिभाषा पूर्वं बाधिता अभूत्, तद्वद् एव प्रकृते णोनः इति सूत्रकारणात् अलोन्त्य इति परिभाषा बाधिता अभूत्। कुतः? णि नेता इत्यत्र णि धातुः अन्त्यः ण नास्ति, णस्य खलु नः विधेयः, अत्र तु इ अस्ति। तर्हि उच्यते एषा परिभाषा या मूले उक्ता का अन्त्यबाधे अन्त्यसदेशस्य कः अर्थः पठितः? अलोन्त्यपरिभाषायाः अप्रवृत्त्या तस्याः अप्रवृत्तिः जाता वर्तते णोनः इति आरम्भद्वारा। अन्त्यस्य कार्याभावे सति अन्त्यसमीपवर्तिनः कार्यं भवति इति। अन्त्यसदेशस्य अर्थात् अन्त्यसमीपवर्तिनः इत्यर्थः। एवं खलु। अतः प्रकृते अन्त्यसमीपवर्ती यः अस्ति ण, अन्त्यः कः इ, तत्समीपवर्ती कः ण, तस्य स्थाने नत्वं भवति, नी इति लभ्यते, नेता इति रूपं सिद्धं भवति। एवं खलु। तदेव कथयन् अस्ति णोनः इति धात्वादेः णकारस्य विहितं नत्वं नेता इत्यत्र एव स्यात्। नाम णोनः इत्यनेन यद् णत्वं विहितं तद् नेता इत्यत्र एव स्यात्, परन्तु नमति इत्यत्र न स्यात्। कुतः? यतोहि नमति इत्यत्र मूलधातुः कः? णं प्रह्वत्वे, णमप्रह्वत्वे इति। तत्रापि तत्र नाम अनुबन्धलोपः कृतश्चेत् मकारान्तः एषः धातुः लभ्यते णम् इति। ततः णोनः, णः इति षष्ठी अलोन्त्यस्य इति परिभाषा आगन्तुम् उद्युक्ता भवति, परन्तु णम् इत्यत्र अन्ते णकारः एव न लभ्यते। एवं खलु। मकारः अस्ति, अतः तस्याः बाधः जातः। बाधः जातः यदि अन्त्यबाधे अन्त्यसदेशस्य इति परिभाषाया तत्र उपस्थातव्यं खलु। अस्तु, सापि यदि उपतिष्ठते तर्हि अन्त्यस्य समीपे कः अस्ति? णम् इत्यत्र णकारः अस्ति वा? न। कः अस्ति? णकारोत्तरवर्ती अकारः अस्ति। तस्य किं णत्वं भवति वा? क्षन्तव्यं, तस्य किं नत्वं भवति वा?
अथवा तस्य नत्वम् उक्तं वर्तते वा? न, णोनः इत्यत्र णकारस्य नत्वम् उक्तं वर्तते। एवं खलु? तर्हि एषा तु अव्यवस्था उत्पन्ना पुनरपि। अस्तु, भवता सर्वम् अदमुयं तद् एतत् सर्वं साधितम् अङ्गीकुर्मः। अत्र कथं समन्वयनं करोति इति पूर्वपक्षी आरोहणं कृतवान् अस्ति इदानीम् उत्तरपक्षस्य सिद्धान्तिनः सिद्धान्तस्य उपरि। एवं खलु? अतः अधुना एवं त्वया न चिन्तनीयं। तिष्ठ भोः। यद्यपि युक्तिः दर्शिता, परन्तु एवं न भवति। श्रूयताम्। अत्र सम्यक्तया परिभाषायाः अर्थः भवता न गृहीतः। श्रूयताम्। मैवम् इति तस्य कृते आदौ उच्यते। न, तथा न, तिष्ठतु। अग्रे कथयति। अलोन्त्यपरिभाषायाः अप्रवृत्त्या, नाम परिभाषार्थं सम्यक्तया जानातु भवान् आदौ। कथयति, अलोन्त्यपरिभाषायाः अप्रवृत्त्या अन्त्यसदेश अनन्त्यसदेशयोः युगपत्प्राप्तौ अन्त्यसदेशस्य एव भवति इति परिभाषार्थः इति क्षणसम्प्रसारणे इति सूत्रे भाष्ये स्पष्टं प्रपञ्चितत्वात्। शृण्वन्तु, पुनः पश्यन्तु किमुक्तं। अस्याः परिभाषायाः वस्तुतः अर्थम् अवगच्छतु। नाम भाष्यकारस्य इष्ट्या, भाष्यकारस्य इच्छया अत्र कः अर्थः सम्भवति तत् पश्यतु। किम् अवधानेन पश्यन्तु अत्र पुनः। अलोन्त्यस्य परिभाषायाः प्रवृत्त्या अन्त्यसदेश अनन्त्यसदेशयोः, नाम अन्त्यसमीपवर्तिनः न अन्त्यसमीपवर्तिनः, अनयोः द्वयोः युगपत् प्राप्तौ। नाम युगपत् तत्र प्राप्तिः भवति इति कृत्वा अन्त्यसदेशस्य एव, नाम समीपस्थः यः भवति तस्य एव भवति। कः? यः कोऽपि आदेशः इति परिभाषार्थः। नाम अयं परिभाषार्थः वर्तते इति शयनसम्प्रसारणे इत्यत्र भाष्ये प्रपञ्चितं। परन्तु अन्त्यसदेश अनन्त्यसदेशयोः मध्ये अन्त्यसदेशस्य एव आदेशः भवति खलु। तर्हि अस्माकं दोषः तु अस्माभिः विचारितः कृतः विचारः तु एतावता इतोपि तत्रैव खलु स्थितः। णम् इत्यत्र तु अन्त्यसदेशः अकारः, अनन्त्यसदेशः णकारः। णम् इत्यत्र नाम अन्त्यस्य समीपस्थः कः? णकारोत्तरवर्ती अकारः। अनन्त्यसमीपः कः? नाम अन्त्यसमीपः यः नास्ति सः कः? सः णकारः। तयोः उभयोः किं कथयति भाष्ये मतं पुरस्कृत्य किं कथयति? अन्त्यसदेश अनन्त्यसदेशयोः युगपत्प्राप्तौ, नाम युगपत्प्राप्तिः यत्र भवति। प्रकृते तु युगपत्प्राप्तिः नास्ति खलु। णोनः इत्यनेन अन्त्यसदेशस्य अनन्त्यसदेशस्य इत्यनयोः द्वयोः अपि युगपत्प्राप्तिः नास्ति खलु। कस्य? णत्वस्य। अत्रैव समाधानम् अस्ति। चिन्तयामः, पश्यन्तु। युगपत्प्राप्तिः नास्ति खलु। न तु मकारस्य प्राप्तिरस्ति न च अकारस्य प्राप्तिरस्ति। कस्य? णत्वस्य। तत्र अन्त्यसदेशस्य एव भवति इति परिभाषार्थः। अयं परिभाषायाः अर्थः वर्तते इति शङ्करसम्प्रदाने इति सूत्रे प्रपञ्चितम्। अत्र च वयं पश्यामः अन्त्यसदेशस्यापि प्राप्तिः नास्ति, अनन्त्यसदेशस्यापि प्राप्तिः नास्ति। यः णकारः अस्ति तस्य णत्वस्य प्राप्तिः वर्तते। अतः एषा परिभाषा एव अत्र नोपतिष्ठते। अतः इदमपि अत्र नोपतिष्ठते। किं प्रायः अलोन्त्यस्य इति तु सूत्रान् नोपतिष्ठते। एषापि अत्र नोपतिष्ठते। यतोहि युगपत्प्राप्तिः नास्ति। द्वयोः स्थाने णत्वस्य प्राप्तिः नास्ति। अस्तु, तथापि अग्रे पश्यामः किं लप्स्यते, किम् अग्रे कथयन् अस्ति। कथयति, यद्यपि शयनसम्प्रसारणम् इति सूत्रे भाष्ये
क्षन्तव्यं। यद्यपि शङ्गसम्प्रसारणे इति सूत्रे प्रकृतसूत्रे च, नाम प्रकृतसूत्रं किम्? अदसोसेर्दाल्लोमः अनन्त्यविकारे अन्त्यसदेशस्य इति परिभाषा पठिता। तत्र परिभाषा कथं पठिता वर्तते? अनन्त्यविकारे अन्त्यसदेशस्य, नाम अनन्त्यस्य विकारे सति अन्त्यसदेशः यः वर्तते, नाम अन्त्यसदृशः यः वर्तते तस्य इति परिभाषा पठिता। तथापि सा अत्र अर्थतः सङ्गृहीता, नाम अत्र अर्थतः सङ्ग्रहः कृतः वर्तते। क्व? दीक्षितेन अन्त्यबाधे अन्त्यसदेशस्य। वस्तुतः परिभाषा कथमस्ति? अनन्त्यविकारे अन्त्यसदेशस्य इत्येवं रीत्या परिभाषा वर्तते। क्षन्तव्यः। एवं खलु? अस्तु, अत्र अद्यतनपाठस्य समयः अतीतः। इतः अग्रे एतं विचारं पुनः उद्भाव्य पुनः अग्रे वयं पठिष्यामः। अद्यतनपाठमत्रैव उपसंहरामः। एतत् पूर्वपक्षं किञ्चित् बुद्धौ स्थापयित्वा अग्रे पठिष्यामः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्य अस्माकं क्रमे 61तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।